Welcome to Astroved. You're listening to Astroved's podcasts. ఓం శ్రీ గురుభ్యో నమః. హరిః ఓం. ఉమోపాక్త సమస్త దుర్దక్షయద్వారా శ్రీ మహాలక్ష్మీ ప్రసాద సిద్ధిద్వారా అష్టైశ్వర్య సమృద్ధ్యర్థం ధనధాన్య సమృద్ధ్యర్థం ऋण विमोचन सिद्ध्यर्थं सर्वाभीष्ट सिद्ध्यर्थं यदा शक्ति महालक्ष्मी मंत्र जपम् अद्य करिष्ये. ध्यानम्. सरसिजनिलये सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्. विष्णुपत्नीं क्षमां देवीं माधवीं माधवः प्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभाम्. अष्टस्रक्परशुं गतेषु कुलिशं पद्मं दुनुकण्डिकां दण्डं शक्तिमसिं च शर्मजलजं घण्टां शुराभाजनम् शूलं पाशसुदर्शने च ददतीं हस्तैः प्रवालप्रभां सेवे सैरिव मर्दिनीं इह महालक्ष्मीं सरोजस्थितां. लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्त देववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवां ब्रह्मेन्द्र गङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां. महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्. ॐ लं पृथिव्यात्मिकायै गन्धं समर्पयामि. हम आकाशात्मिकायै पुष्पाणि समर्पयामि. यं वायवात्मिकायै धूपमघ्रापयामि. रं अग्न्यात्मिकायै दीपं दर्शयामि. वं अमृतात्मिकायै अमृतं महानैवेद्यं निवेदयामि. संसर्वात्मिकायै ताम्बूलादि सर्वोपचारान् समर्पयामि. ॐ ऐं ह्रीं श्रीं क्लीं सौः जगत्प्रसूत्यै नमः. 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 ॐ ऐं ह्रीं श्रीं क्लीं सौः जगत्प्रसूत्यै नमः।
ॐ ऐं ह्रीं श्रीं क्लीं सौ जगत्प्रसूत्यै नमः। ॐ ऐं ह्रीं श्रीं क्लीं सौ जगत्प्रसूत्यै नमः। ॐ ऐं ह्रीं श्रीं क्लीं सौ जगत्प्रसूत्यै नमः। ॐ ऐं ह्रीं श्रीं क्लीं सौ जगत्प्रसूत्यै नमः। ॐ ऐं ह्रीं श्रीं क्लीं सौ जगत्प्रसूत्यै नमः। ॐ ऐं ह्रीं श्रीं क्लीं सौ जगत्प्रसूत्यै नमः। ॐ ऐं ह्रीं श्रीं क्लीं सौ जगत्प्रसूत्यै नमः। ॐ ऐं ह्रीं श्रीं क्लीं सौ जगत्प्रसूत्यै नमः। ॐ ऐं ह्रीं श्रीं क्लीं सौ जगत्प्रसूत्यै नमः। ॐ ऐं ह्रीं श्रीं क्लीं सौ जगत्प्रसूत्यै नमः। ॐ ऐं ह्रीं श्रीं क्लीं सौ जगत्प्रसूत्यै नमः। ॐ ऐं ह्रीं श्रीं क्लीं सौ जगत्प्रसूत्यै नमः। Thank you for listening to Astroveds podcast. Visit us at www.astroved.com to know more.